जगदम्बिकायै नमः। अथाष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशचापबाणहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानी। ॐ ऋषुरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु चैत्येष्वसुरेश्वरः। ततः कोपपराधीन चेताः शुम्भप्रताप्तवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्याः खड्शीतिरुदायुधाः पम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः। कोटिवीर्याणि 50 सुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया। कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भवभैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरम्। ततः सिंहो महानद मतीव कृतवान् नृप घण्टास्वेन तन्नाद मम्बिका चोपबृंहयत्। धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना। तं निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः। एतस्मिन्नन्तरे भूप विनाशाय सुरदृशां भवायामरसिंहानां मतिवीर्यबलान्विताः। ब्रह्मेश गुह्य विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणा शक्तिर्ब्रह्माणीशाभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा। कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारं खड्गहस्ताभ्युपाययौ। यज्ञवाराहमदुलं रूपं या बिभ्रतो हरेः शक्तिः समाप्ययौ तत्र वाराहीं बिभ्रती तनुम्। नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतिः। वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा। ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तमसुराः शीघ्रं मम प्रीत्याह चण्डिकां। ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषण चण्डिका शक्तिरित्युग्रा शिवा शतनिनादिनी। सा चाह धूम्रजटिलमीशानमपराजिता तु तत्त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः। ब्रूहि शुम्भं निशुम्भं च दानमावधिगर्वितौ
ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रायात पातालं यदि जीवितुमिच्छथ बलावले पादथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मक्षिवाः पिशितेन वः यतो नियुक्तो दौत्येन तया देव्यः शिवः शिवम् शिवदूतीति लोकेऽस्मिस्ततः साक्षातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षा पूरिता जगमुर् यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्यरिष्टिवृष्टिभिः ववर्षुरुद्धतामरसास्तां देवीममरारयः स च तान् प्रहितान् बाणान् शूलशक्तिः परस्वधान् इच्छेदलीलयाध्यामात् धनुर्मुक्तैर्महेषुभिः तस्याग्रसस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलोज्ज्वलाक्षेप अद्वीर्यान् हतौजसः प्रहमाणी चाकरोक्षत्रून् एन् अस्मधावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्या जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रिकुलिशुपातेन शतसो दैत्यदानवाः ते दुर्विदारिताः पृथिव्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता द्रष्टाग्रवक्षसः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांश्चाखादाथ सा तदा इदमातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विवधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत् यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः यूधे सा गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रीश्ववज्रेण रक्तबीजमताडयत् कुलसेनाहतस्याशु बहुशुस्रावशोणितम् तमुत्तस्थुस्ततो योधास्तत्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि योधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरित्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बबाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रितं सुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावशम्भवैः सहस्रो जगदव्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहन पृथक्
मात्रीः कोपशमाविष्टो रक्तबीजो महासुरः तस्याह तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेन संक्षतशोऽसुराः तैश्चासुराश्रिक्षम्भूतैरसुरैश्चकलं जगत् व्याप्तमासीत् ततो देवा भयमाजगमुरुत्तमम् तान् विशष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मक्षस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्षत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षमाणास्त्वया चोग्रा नाचोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानत् गदया तत्र चण्डिकां नाचास्या वेदनां चक्रे गदापातोल्पिकामपि तस्याह तस्य देहात्तु बहुशुस्रावशोणितम् एतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण वाडैर्रसिभिरिष्टिभिः जघान रक्तबीजं तं चामुण्डा पीतशोणितं सा पपात महीपृष्ठे शस्त्रशङ्घसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुल ममापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता श्रीमदोद्धतः ॐ जय जय श्रीमार्कण्डेय पुराणे शावर्णिके मनवन्तरे देवी माहात्म्ये रक्तबीजनाम् अष्टमः